ओम श्री परमात्मने नमः। गीताभ्यासे 12-17 यो न रुष्यति न द्वेष्टि, यो न रुष्यति न द्वेष्टि, न शोचति न काङ्क्षति। पदच्छेदे यः न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति, शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः। पदच्छेदे शुभ अशुभ परित्यागी भक्तिमान् यः सः मे प्रियः। वाक्यांशशः विश्लेषण। I have the columns here. अनुक्रमाङ्कः कर्तृपदीयाः कर्मपदीयाः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः। यः न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति, यः भक्तिमान् शुभाशुभपरित्यागी भवति सः मे प्रियः भवति। अन्वयशः शब्दाभ्यासः। यः न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति। यः यत् सर्वनाम अत्र पुल्लिङ्गं प्रथमा एकवचनं, न अव्ययं नो नाट्। रुष्यति रुष् धातोः लटि प्रथमपुरुषः एकवचनं। रुष् रुषं तुष्टौ, टु बी डिलैटेड, टु रिजॉइस, टु बी हैप्पी, टु फिल विथ प्लेजर। दिवादिः चतुर्थगणीयः परस्मैपदी अकर्मकः सेट। द्वेष्टि द्विष् धातोः लटि प्रथमपुरुषः एकवचनं। द्विष् द्विषं अप्रीतौ, टु हेट, टु डिस्लैक, टु ग्रज। अदादिः द्वितीयगणीयः उभयपदी सकर्मकः अनिट्। शोचति शुच् धातोः लटि प्रथमपुरुषः एकवचनं। शुच् शुचं शोके, टु वरी, टु सॉरो, टु ग्रीव। भ्वादिः प्रथमगणीयः परस्मैपदी अकर्मकः सेट। काङ्क्षति काङ्क्ष धातोः लटि प्रथमपुरुषः एकवचनं। काङ्क्ष काक्षिं काक्षिं। काङ्क्षायां टु डिज़ायर, टु लॉन्ग फॉर, टु विश। भ्वादिः प्रथमगणीयः परस्मैपदी सकर्मकः सेट। यः शुभाशुभ परित्यागी भक्तिमान्। शुभाशुभ परित्यागी शुभाशुभ परित्यागिन् विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। शुभं वा अशुभं वा इति मननस्य परित्यागः अस्य अस्ति इति शुभाशुभ परित्यागी। शुभं शुभ एडजेक्टिव, शुभ क शाइनिंग ब्राइट ब्यूटीफुल हैंडसम। जंघे शुभे सृष्टवतस्तदीये, ऑस्पिशियस लकी हैप्पी फॉर्चुनेट। भक्तिमान भक्तिमत् विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। भक्ति डिवोशन। सः मे प्रियः सः तत् सर्वनाम पुल्लिङ्गं प्रथमा एकवचनं। मे अस्मत् सर्वनाम षष्ठी एकवचनं। प्रियः प्रिय डियर विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। यः न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति, शुभाशुभ परित्यागी। He who rejoices not, hates not, grieves not, desires not, who does not regard foreboding good or evil. यः भक्तिमान् स मे प्रियः। He who is full of devotion is dear to me. छंदो विश्लेषण। यो न रुष्यति न द्वेष्टि अष्टाक्षराणि। तिन द्वे एतेषां मात्राः एका द्वे द्वे। न शोचति न काङ्क्षति अष्टाक्षराणि। न काङ्क्ष एतेषां मात्राः एका द्वे एका। शुभाशुभपरित्यागी अष्टाक्षराणि। परित्या एतेषां मात्राः एका द्वे द्वे। भक्तिमान् यः स मे प्रियः अष्टाक्षराणि। स मे प्रि एतेषां मात्राः एका द्वे एका। अस्मिन् द्वादशाध्याये सप्तदशे श्लोके अनुष्टुप् छन्दः स्वाध्यायः नोट्स् ऑफ सेल्फ स्टडी। द फ्रेजेस न रुष्यति न द्वेष्टि न शोचति आर akin to हर्षामर्ष भयोद्वेगैः मुक्तः in 12-15 with correspondence between रुष्यति हर्षः, द्वेष्टि
amarshah, shochati, udvegaha, na kankshati is akin to satatam santushtaha in 12-40. A new, the 21st virtue mentioned is Shubha Parityag. We develop certain hypothecations unknowingly, unwittingly. Say, wearing this shirt has always proved successful. Implicit in such hypothecation is desire for success, or in a broader context, the desire for the result of a karma. The karma phalam to be positive. This contradicts the basic advice, Ma karma phala hetur bhu 2-47. Let not the fruits of action be thy motive. You would certainly like to forsake what is ashubham, is inauspicious. Here, the advice is to also forsake what is shubham. Etymologically, the word shubham is from shubh, to look beautiful. Is the job of a sweeper shubham karma? Certainly not as shubham as that of a manager. But would a manager sit on a chair which has not been dusted and there is no sweeper around? As such, the situation prior to every karma is ashubham only. This has been stated beautifully in Sarva Arambha Doshena Dhume Nagriva Vritaha 18-48. All enterprises are enveloped by imperfections as fire by smoke. Every exercise problem in a mathematics textbook is difficult until it is solved. It is virtuosity to forsake the concept of Shubham or Ashubham. It is virtuosity to be Shubha Shubha Parityagi. Harboring concepts of Shubham or Ashubham is lack of devotion. One who is Bhaktiman will be Shubha Shubha Parityagi and will be Me Priya Shubhamastu. The text can be read and downloaded from my blog Biplos, to which links are given in the description box. Good. Shubhamastu.